जय श्रीराम। श्रीराम रक्षास्तोत्रम। अस्य श्रीराम रक्षास्तोत्र मंत्रस्य बदकवशकऋषि सीतारामचंद्र देवता अनुष्टुप चंद्र सीताशक्ति श्रीमान हनुमान केलिकम श्रीरामचंद्र प्रीत्यर्थम राम रक्षास्तोत्र पारायणे विनियोगः ध्यानं ध्याये राजानुबाहुं दृशशरधनुषं बद्ध पद्मासनस्थं पीतं वासोव पादं नवकमलधरस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढ सीतामुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुर्जटामण्डलं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामकुटमण्डितं शासितोर्णधनुर्बाणपाणिं रक्तं चरान्तकं स्वलीलया जागत्रात्तु माविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः प्रापघ्नीं सर्वकामदां शिरो मे राघवः साधुफलं दशरथात्मजा कौसल्ययोदृशौ सातु विश्वामित्रप्रियः श्रुति ग्रहणं पातु मखत्राता मुखं सौमित्री वत्सलः जिह्वां विद्यानिधिः पातु कंठं भरतवन्दितः स्कन्दौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्यजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटिं पातु शक्तिनी हनुमत्प्रभु ऊरु रघुत्तमः सातु रक्षः कुलविनाशकृत् जाननी सेतु कृत्पातु जिङ्घे दशमुखान्तः पादौ भीषणश्रीदः पातु रामोऽखिलं वपुः सियेतां रामबलोपेतं रक्षां यशुः कृति पठेत् न चिरायुसुखी पितृविजयी विनयी भवेत् पातालभूतलव्योम चारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनाभिः रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् वरो सलिष्यते पापैर्भुक्तिः मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य कारस्ताः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताग्न सर्वत्र लभते जयमङ्गलं